ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे 19 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे आदौ तावत् तत्र वयसि प्रथमे इति सूत्रस्थः विचारः कृतः। तत्र अस्य सूत्रस्य अर्थः दृष्टः यत् प्रथमवयोवाचिनः अदन्तात् स्त्रियां ङीप् स्यात् इति। तत्र कुमारी इति रूपं साधितं। कुमारशब्दात् वयोवाचकात् स्त्रीत्वविवक्षायां ङीपि सति कुमारी इति रूपं साधितं। तदनन्तरं वयस्य चर्म इति वाच्यम् इति अग्रे तत्र वार्तिकं पठितं। नाम सूत्रे तत्र वयसि इति नाम तत्र प्रथमे इति अपनीय चरमे वयसि इति वक्तव्यमिति, अचरमे वयसि इति वक्तव्यमिति। नाम अन्तिमं वयः इति न, ततः प्राक्तन अवस्थाः याः भवन्ति वयसः तद्वाचकेभ्यः शब्देभ्यः ङीप् प्रत्ययः स्त्रीत्वविवक्षायाम् इति अर्थः दृष्टः। वधूटी चिरण्टी इति रूपद्वयं साधितं। तत्र उक्तं वधूटचिरण्टशब्दौ यौवनवाचिनौ इति उक्तम्। अदन्तादेव भवति। नाम वयोवाचकः शब्दः चेत् अदन्तः अपि अपेक्षितः। अतः तत्र नाम शिशु इति शब्दात् ङीप् प्रत्ययः अत्र न भवति। ततः कन्याशब्दादपि न भवति। कुतः कन्यायाः कनेन च इति तत्र उक्तं। कन्याशब्दोऽपि वयोविशेषवाचकः एव। तदनन्तरं तत्र द्विगोः इति सूत्रम् अस्माभिः पठितं। तत्र अदन्ताद्विगोः ङीप् स्यात् इति अर्थः सूत्रस्य दृष्टः। त्रिलोकी इति रूपं साधितं। ततः तत्र त्रयाणां लोकानां समाहारः तद्धितार्थोत्तरपदसमाहारः चैतन्येन द्विगुः भवति। अतः कृत्वा द्विगोः इत्यनेन स्त्रीत्वे तत्र त्रिलोकी इति रूपं साधितम्। अत्र अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः इत्यनेन स्त्रीत्वञ्च उच्यते। तच्च अस्माभिः अग्रे पठिष्यते इति उक्तमेव। तदनन्तरम् अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितृकी इति सूत्रं पठितम्। अस्य सूत्रस्य अर्थः तत्र दृष्टः। अपरिमाणान्तात् विस्ताद्यन्ताच्च द्विगोः ङीप् न स्यात् तद्धितलुकि सति इति। तत्र उदाहरणं साधितं। पञ्चभिः अश्वैः क्रीता पञ्चाश्वा इति। तदेव अत्र आर्हि अष्टकप्रत्ययः भवति। तस्य अध्यर्थपूर्वद्विगोर्लघुसंज्ञायाम् इत्यनेन लुक् भवति इति। ततः द्वौ बिस्तौ पचति द्विबिस्ता इति उदाहरणं तत्र अस्माभिः साधितं। द्व्याचिता द्विकम्बल्या इति उदाहरणं तु साधनीयं वर्तते। तत्र बिस्तशब्दस्य परिमाणवाचकत्वं भवति इति अस्माभिः तत्र पठितं। व्याख्यासु अपि तत्र दृष्टं। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। आचितो दशभाराः इत्यमरः। नाम द्व्याचितेति इतः तत्र आरब्धवान् खलु व्याख्यातः स्थूलाक्षरैः। तदनन्तरं तत्र तदेव आचितो दशभाराः इति अमरः। तुलास्त्रियां परशतं भारः
स्याद्विंशतिः पुमान् इति च द्वावाचितौ वहतीत्यर्थे आढकाचितपात्रात् खोन्यतरस्यां द्विगोष्ठंश्च इति खठनोरभावे प्राग्वतीयष्ठञ् अध्यर्थ इति तस्य लुक् अनेन द्विगोः इति किमपि निषिद्धे टापि द्व्याचिता शकटी इति रूपं भवति इति उक्तम् इति व्याख्यागतः एतावांश्च विशेषः तत्र अस्माभिः पठितः। ततः तत्र अग्रिमम् उदाहरणम् अधुना अस्माभिः वर्तते पठनीयम्। अग्रे उदाहरणं व्याख्यात्रा उच्यमानं वर्तते द्विकम्बल्येति। आम्, अत्र इदमपि स्मर्तव्यं यत् एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च 19 पाठः सम्पन्नः। अधुना तावत् 20तमः पाठः अथवा 20 पाठः स्त्रीप्रत्ययप्रकरणस्य आरब्धो भवति। एवं खलु? अतः तत्र उच्यते अग्रे द्विकम्बल्येति। मूले उक्तं खलु द्विकम्बल्या इति। तत्र कथयति कम्बलस्य प्रकृतिभूतं द्रव्यं कम्बल्यम् ऊर्णापलशतम्। ऊर्णा नाम मेषादिलोमविशेषः भवति खलु। तस्यैव कश्चन राशिविशेषः ऊर्णापलशतशब्देन व्यवह्रियते वा इति चिन्तयामि। अतः एव कम्बलस्य प्रकृतिभूतं द्रव्यं नाम येन ऊर्णादिना अथवा यया ऊर्णया तत्र कम्बलस्य निर्माणं क्रियते तस्य कृते उच्यते। कथयति तदर्थं विकृतेः प्रतिकृतौ इत्यर्थे कम्बलाच्च संज्ञायाम् इति यत् नाम कम्बल इति शब्दात् यत् इति प्रत्ययः भवति संज्ञायां गम्यमानायाम्। एवं खलु? तत्र उच्यते द्वाभ्यां कम्बल्याभ्यां क्रीता नाम यति सति कम्बलशब्दात् कम्बल्य इति शब्दः खलु सिद्धः भवति। अतः ततः उच्यते द्वाभ्यां कम्बल्याभ्यां क्रीता इति विग्रहे कथयति तेन क्रीतमिति ठञः तेन कृतमित्यनेन ठञ् भवति, परन्तु तस्य अध्यर्थ इति लुक् अर्थात् अध्यर्थपूर्वद्विगोर्लुगुसंज्ञायाम् इत्यनेन लुक् भवति। द्विगोः इति ङीपि अनेन प्रतिषेधे टाप् इति द्विगोः इत्यनेन सूत्रेण तत्र ङी प्रत्ययो भवति। ङीपि सति अनेन सूत्रेण तत्र निषेधः भवति। केन? अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धिलुकी इति। एवं खलु? अतः टाप् एव भवति। अपि च रूपं किं सिद्धं भवति? द्विकम्बल्या इति वा न वा इति अत्र विशेषः। अतः कम्बल्यान्तादपि तत्र ङि प्रत्ययः न भवति। तस्य निषेधस्य उदाहरणमिदं दृष्टम् अस्माभिः। अग्रे उच्यते नन्नोत्तर न तद्धितलुकि इत्येव अस्तु। तत्र सूत्रमग्रे एकं पठिष्यते। नैव, तत्तु लुक् तद्धितलुकि अस्ति यद् मया अन्यथा स्मृतम्। एतत् सूत्रविषये एव कथयन्नस्ति। किं न तद्धितलुकि इत्येव अस्तु नाम सूत्रं यद् वर्तते तत्र अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितलुकि एतावत् दीर्घसूत्रं किमर्थं कर्तव्यं? न तद्धितलुकि इत्येव उच्यते। कथयति कुतः इति चेत् कथयति तावतैव पञ्चभिः अश्वैः क्रीताः पञ्चाश्वा इति सिद्धेः अपरिमाण इति मास्तु नाम न तद्धितलुकि इति ग्रहणं न क्रियते चेदपि तत्र पञ्चाश्वा इति रूपं सिद्ध्यति खलु। अतः अपरिमाणविस्ताचितकम्बल्येभ्यः इति एतावत् सर्वं वक्तव्यमिति नास्ति। कथयति एवञ्च द्व्याचिता द्विकम्बल्या इत्यपि सिद्धेः विस्तादिग्रहणमपि मास्त्विति आह नाम विस्तादिग्रहणमपि न कर्तव्यम्
इति उच्यते। किमाह परिमाणान्ताद्विति मूले उक्तं खलु परिमाणान्तात् द्व्याढकी इत्यस्ति। तत्र अस्मिन् उदाहरणे नाम तत्र कुतः अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितृकी इत्यस्मिन् सूत्रे किमर्थं न तद्धितृकी इत्येतावदेव सूत्रं कर्तुं न शक्नुमः। तत्र परिमाणान्तात् द्व्याढकी इत्येव तत्र वक्तव्यम् इति कुतः? तत्र इदम् उदाहरणम् अथवा इदं मतं प्रदत्तं किं परिमाणान्ताद्विति अग्रे कथयति। अत्र विवेचनं कुर्वन् अग्रे व्याख्याता कथयति गुञ्जाः पञ्चतु माषः स्यात् सुवर्णस्तु षोडश फलं सुवर्णाश्चत्वारः पञ्चवाभिप्रकीर्तितम्। एवं खलु। इदानीं तत्र अस्माभिः विचारः आरब्धः वर्तते परिमाणान्तात् द्व्याढकी इति। नाम अपरिमाणान्तादेव तत्र टाप्, यत्र परिमाणान्तत्वं भवति तत्र द्व्याढकी इति भवति। एवं खलु। तर्हि एतेन अस्माभिः यत् पूर्वम् उदाहरणं गतपाठे साधितं किं द्वौ बिस्तौ पचति द्विबिस्ता, तत्र परिमाणान्तत्वं बिस्तशब्दस्य अस्ति वा न वा, अपि च प्रकृते अपि। नाम यद् प्रत्युदाह्रियमाणं वर्तते परिमाणान्तात् तु द्व्याढकी इति। अत्र आढकशब्दस्य परिमाणान्तत्वं वर्तते। आम्, परन्तु बिस्तशब्दः भिन्नः, आढकशब्दः भिन्नः। एवम् आढकशब्दस्य विषये इदानीम् उच्यमानं वर्तते। नाम एभिः श्लोकैः आढकं नाम किम्, आढकस्य परिमाणं कियत् भवति इति उच्यमानं वर्तते। पूर्वं वस्तुतः गतपाठे बिस्तशब्दस्य परिमाणान्तत्वं न वक्तव्यं, यतोहि सूत्रार्थे किम् उक्तम्, अपरिमाणान्तात् बिस्ताद्यन्ताच्च। तर्हि नैव तत्र परिमाणान्तत्वमेव अस्ति, यतोहि अपरिमाणान्तत्वस्य उदाहरणं किं, पञ्चभिः अश्वैः क्रीताः पञ्चाश्वा। तत्र तु अपरिमाणान्तादिति अप्राप्ते बिस्तादयः पठिताः इति अस्माभिः पूर्वमेव पठितम्। आम्, अस्तु, स्पष्टः। मम ईषद्भ्रान्तिः जाता आसीत्। अस्तु, इदानीम् अत्र आढकशब्दस्य परिमाणम् उच्यमानं वर्तते। केन? अग्रे ग्रन्थकारेण कांश्चन श्लोकान् उक्त्वा, स्मृतिश्लोकान् उक्त्वा किं कथयति, गुञ्जाः पञ्चतु माषः, नाम पञ्चगुञ्जाः माषः इति उच्यते। तत्र गुञ्जा इति शब्दः कोशेषु बहुषु अर्थेषु प्रयुक्तः वर्तते। अत्र द्रष्टव्यं, नाम पञ्चगुञ्जानां यावत् परिमाणं भवति तावत् परिमाणं एकस्य माषस्य भवति इति उच्यते। गुञ्जाः पञ्चतु माषः स्यात् ते सुवर्णस्तु षोडश इति। ते षोडश के माषाः इति चिन्तयामः। षोडशमाषाः सुवर्णः इति उच्यते। फलं सुवर्णाश्चत्वारः, तत्र चत्वारः सुवर्णाः फलम् इत्युच्यन्ते। तत्र ऊर्णाफलम् इत्यत्र आगतं खलु, ऊर्णाफलशतं। ऊर्णानां शतं फलानि, ऊर्णाफलानां शतम् इति पूर्वम् एकः शब्दः आगतः आसीत्। तत्र फलशब्दस्य एतम् अर्थं भवन्तः अवगच्छन्तु। खलु, नाम षोडशमाषाः तत्र फलम् इत्युच्यन्ते। फलं यद्यपि एतस्य तत्र मांसः, आमिषम् इत्यपि अर्थः भवति। प्रकृते ते इति बहुवचनत्वेन उक्तं खलु। ते इत्यनेन गुञ्जाः इत्यस्य एव सम्बन्धः वा अथवा माषः इति प्रथम एकवचनान्ततया दृश्यते मूले, तस्यैव वचनविपरिणामेन
ते षोडशमासाः सुवर्णः इति इति एकः सुवर्णः भवति इति परिमाणं तत्र ग्राह्यं वा इत्यपि अत्र चिन्तनीयम्। अहं चिन्तयामि मासाः सुवर्णत्वेन ग्राह्याः। तत्र मासशब्दस्य विभक्तिविपरिणामेन ते इति बहुवचनत्वेन अन्वयः विपरिणामेन ते इत्यनेन सह अन्वयः कर्तव्यः इति चिन्तयामि। अस्तु, तर्हि किमुच्यते? फलं सुवर्णाश्चत्वारः इति। नाम चत्वारः सुवर्णाः फलम् इत्युच्यन्ते। पञ्चवापि प्रकीर्तितम् अथवा पञ्चसुवर्णाः एकं फलम् इत्यपि उच्यते। फलद्वयं तु प्रसृतं। फलद्वयं प्रसृतम् इत्युच्यते द्विगुणं कुडवं मतं। नाम फलद्वयं प्रसृतं भवति, तादृशं प्रसृतद्वयं कुडवम् इति भवति। चतुर्भिः कुडवैः प्रस्थाश्चत्वारः आढकः। एवमेव चत्वारः कुडवाः ये भवन्ति तेषां यावत् परिमाणं भवति तावत् परिमाणम् एकस्य प्रस्थस्य भवति। चतुर्णां प्रस्थानाम् एकः आढकः भवति। प्रस्थाश्चत्वारः आढकः इति आढकशब्दस्य परिमाणवाचकत्वम् अत्र उक्तं वर्तते इति भावः। सम्यक्। अतः अपरिमाणान्तात् इत्युक्तं खलु, अतः परिमाणवाचकान्तात् न भविष्यति, परन्तु बिस्त आचितकम्बल्य इत्यादीन् विहाय इत्यपि स्मर्तव्यं। तेषां च परिगणनं तत्र सूत्रे कृतमेव। समीचीनं। ततः प्रकृते अग्रे कथयति व्याख्याता द्वौ आढकौ पचति। एतावता तत्र कः नाम आढकः इति विषयः अस्माकं कृते ग्रन्थकारेण बोधितः। अधुना तत्र अग्रे कथयति द्वौ आढकौ पचति इति विग्रहे आढकाचितपात्रात् खोन्यतरस्याम् इति अग्रे तद्धितेषु पठिष्यते सूत्रं। दिगोष्ठंश्च इति ठन् खनोरभावे प्राग्वतीयष्ठञ् नाम ठञ् इति प्रत्ययः अत्र भवति। तत्सर्वमपि नाम कथमत्र खठनोः अभावे नाम खप् प्रत्ययस्य ठन् प्रत्ययस्य च अभावः कथं भवति इति सर्वं तद्धितेषु ज्ञास्यते। यदा क्रमेण तत्र वयं ठञ् पठन्तः गमिष्यामः। अतः प्राग्वतीयष्ठञ् इति प्रत्ययः भवति तत्र द्व्याढकठञ् इत्यवस्थायाम् अध्यर्थपूर्वविवोर्लुकसंज्ञायाम् इत्यनेन ठञः लुक् भवति इति कथयति अग्रे। अध्यर्थ इति लुक् ततः कथयति। तर्हि किम् अवशिष्टं? द्व्याढक इत्येव अवशिष्टं। द्व्याढक इत्यवस्थायां द्विगोः इति नाम द्विगोः इति सूत्रेण तत्र ङी प्रत्ययः भवति। अतः द्व्याढक इ इति जायते। अतः द्व्याढक इ इत्यवस्थायां तदेव द्व्याढकीति रूपं तदेव द्व्याढक इ इत्यवस्थायाम् अपि यस्येति च इत्यनेन सूत्रेण द्व्याढक इत्यत्र ककारोत्तरवर्तीयः अकारः वर्तते, तस्य अकारस्य लोपः क्रियते। द्व्याढक इ द्व्याढकी इति भवति। अग्रे कथयति न तद्धितलुकि। विषयः कुतः आरब्धः आसीत्? अपरिमाणविस्ताच्चितकम्बल्येभ्यो न तद्धितलुकि इति मा भवतु। न तद्धितलुकि इति एतावदेव सूत्रं भवतु। कथयति न तद्धितलुकि इत्येतावता एव उक्ते अत्रापि ङीपो निषेधः स्यात्। न तावदेव यदि सूत्रमुच्येत तर्हि अत्रापि ङी प्रत्ययस्य निषेधः भवति स्म। द्व्याढकी इति रूपं न भवति स्म, द्व्याढका इति अनिष्टं रूपं भवति स्म। कथयति अतः अपरिमाणात् न तद्धितलुकि इति वक्तव्यं। नाम एवं सूत्रं यथा अस्ति तथैव वक्तव्यमिति भावः। तावति उक्ते द्विविस्ता इत्यादौ परिमाणत्वात् ङीप् निषेधो न स्यात् इति। अतः नाम तदेव न तद्धितलुकि इत्येतावति एव उक्ते सति द्विविस्ता इत्यादौ परिमाणत्वात् नाम परिमाणत्वं तत्र वर्तते, ङीप् निषेधो न स्यात्। ङीप् निषेधोऽपि न स्यात् खलु। न इतः पूर्वं प्राक्तनपन्तौ किमुक्तम्? अतः परिमाणान् न तद्धितलुकि इति वक्तव्यम्।
एतावदपि वक्तुं न शक्यते। यथा सूत्रमस्ति तथैव वक्तव्यं। नाम अपरिमाणान्न तद्धिति लुकि, पूर्वं किमुक्तं? न तद्धिति लुकि एतावदेव भवतु, तत्र अनिष्टता उक्ता। पुनः किम् उच्यमानमस्ति? अपरिमाणान्न तद्धिति लुकि इत्येव भवतु, विस्ताचितकम्बल्य इत्यादीनां ग्रहणं न भवतु। तर्हि यदि तेषां ग्रहणं यदि न क्रियेत तत्र कथयन्नस्ति तावत्युक्ते द्विविस्ता इत्यादौ ये अस्माभिः तत्र परिमाणान्तवाचकात् ङीपः निषेधः पूर्वमुक्तः। परिमाणत्वात् ङीप् निषेधः न स्यात्, परिमाणान्तत्वात् ङीपः तत्र निषेधः न स्यात्। तत्र द्विविस्ति इति अनिष्टं रूपं स्यात्, अतः विस्तादिग्रहणं तत्र कृतं वर्तते इति भावः। तदेव कथयति अतो विस्तादिग्रहणम् अपि इति भावः। अतः सूत्रं यथा कृतं वर्तते तथैव अपेक्षितं वर्तते, तथैव अपेक्षितानां सर्वेषां रूपाणां सिद्धिः भविष्यति, नान्यथा इति। समीचीनम् इति एतत् सूत्रगतः कश्चन विशेषः अत्र भवति। अधुना तावत् वयम् अग्रे गच्छामः। अग्रे सूत्रं भवति काण्डान्तात् क्षेत्रे इति। सूत्रे प्रथमं पदं भवति काण्डान्तात् इति। इदं पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं। क्षेत्रे इति च सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनम् अत्र भवति। तत्र प्रकृते विग्रहः कर्तव्यः। काण्डम् अन्ते यस्य तत् काण्डान्तं, तस्मात् काण्डान्तात् बहुव्रीहि समासः भवति। क्षेत्रे इति सप्तमी विभक्तिः भवति। अनुपसर्जनात् प्रातिपदिकात् प्रत्ययः परश्च स्त्रियाम् इत्यादिकं सर्वम् अनुवर्तते। व्याख्याता कथयति द्विगोः इति न तद्धिति लुकि इति च अनुवर्तते। तदेव अपरिमाणविस्ताच्चितकम्बल्येभ्यो न तद्धिति लुकि इत्यस्मात् न तद्धिति लुकि इत्यस्य अनुवर्तिः भवति। तदाह क्षेत्रे च क्षेत्रेय इत्यादि मूले। क्षेत्रे मूलसूत्रार्थं पश्यामः। क्षेत्रे यः काण्डान्तः, क्षेत्रार्थे प्रयुज्यते यः काण्डान्तः शब्दः, द्विगुः, तत्र द्विगुसमासोऽपि स्यात्, ततः न ङीप्, ततोपि ङीप् नाम तस्मादपि ङीप् न भवति। कदा? तद्धिति लुकि, यदि तद्धिति प्रत्ययस्य तत्र लुक् जातः भवति तर्हि। सम्यक्। तत्र क्षेत्रविशेषः नाम भूभागविशेषः, यत्र कृषिकार्यादिकं क्रियते, तादृशे अर्थे गम्यमाने। क्षेत्रार्थः यदि विवक्षितः भवति अथवा वाच्यः भवति, काण्डशब्दान्तः यः शब्दः, अदन्तः अपि भवेत्, सः द्विगुसंज्ञकोऽपि भवेत्, तादृशात् प्रातिपदिकात् ङीप् प्रत्ययः न भवति स्त्रियां। यदि तद्धित प्रत्ययस्य लुक् अपि तत्र जातः भवति तर्हि एव। अतः तत्र अदन्तलक्षणः टाप् एव भवति। तर्हि किम् उदाहरणं तत्र उदाह्रियते? द्वे काण्डे प्रमाणम् अस्याः द्विकाण्डा क्षेत्रभक्तिः इत्युच्यते। द्वे काण्डे प्रमाणम् अस्याः। व्याख्याता कथयति षोडशारत्न्यायामः दण्डः काण्डमिति स्मृतिः। नाम षोडशरत्निपरिमितः आयामः नाम दैर्घ्यम् अस्ति यस्य दण्डस्य, तादृशः दण्डः काण्डमित्युच्यते। अरत्निः नाम प्रायः हस्तपरिमितम्, अस्माकं कफोणेः आरभ्य हस्ताग्रभागं यावान् भागः भवति सः अरत्निः इति उच्यते इति चिन्तयामि। विशेषस्तु कोशः द्रष्टव्यः। कथयति तावान् आयामः नाम तावत् दैर्घ्यं विस्तारः तत्र अरत्निः इत्युच्यते। अरत्निः इत्युच्यते। सम्यक् कथयति
द्वे काण्डे, काण्डं बोधितवान् नाम काण्डं कथं तस्य अर्थः कः भवति इति उक्त्वा अग्रे विग्रहं प्रदर्शयति। द्वे काण्डे प्रमाणम् अस्याः इति विग्रहे तद्धितार्थोत्तरपदसमाहारे च इति द्विगुसमासे द्विकाण्डशब्दस्य क्षेत्रवर्तित्वे नाम क्षेत्रार्थे इदं प्रयुज्यमानं वर्तते अत्र। नपुंसकत्वशङ्काव्युदासाय नाम नपुंसकत्वमत्र नास्ति इति कृत्वा क्षेत्रभक्तिरिति विशेष्योपादानं नाम विशेष्यमत्र उक्तम्। द्वे काण्डे प्रमाणम् अस्याः द्विकाण्डा क्षेत्रभक्तिः इति। क्षेत्रभक्ति नाम क्षेत्रस्य भागविशेषः, भक्तिः नाम भागः, क्षेत्रस्य भागविशेषः, भूमिभागविशेषः। तादृशः भूमिभागविशेषः अथवा तादृशी भूमिः, तावत् परिमिता भूमिः यस्याः द्वे काण्डे प्रमाणं भवति इति भावः। तद्धितलुकं दर्शयति। नाम कथमत्र कः अत्र तद्धितप्रत्ययः, कस्य तद्धितप्रत्ययस्य अत्र लुक् जातः वर्तते तत् कथयति। किं प्रमाणे द्वयसजिति, प्रमाणे द्वयसज दग्ने मात्रचः इति सूत्रं मूले उक्तं खलु। इति विहितस्य मात्रचः प्रमाणे लः द्विगोर्नित्यम् इति लुकु इति खलु। तत्र प्रमाणे लः इति अग्रे पठिष्यते। तत्र प्राचां लुकः संज्ञा भवति का लः। प्राचीनाः लुक् इत्यस्य कृते तत्र लः इति व्यवहारं कुर्वन्ति। इदं वार्तिकं भवति, तद्धितेषु इदं वार्तिकं पठिष्यते। ततः द्विगोर्नित्यं नाम मात्रचः नित्यतया द्विगोः लोपः भवति इत्युच्यते। एवं खलु। अस्तु, व्याख्याता किं कथयति पश्यामः। द्विकाण्डी रज्जु इति अग्रे गतवान्, परन्तु प्रमाणे द्वयसजित्यतः आरभ्य किं कथयति पश्यामः। न च काण्डात् इत्यस्य प्रातिपदिकविशेषणतया तदन्तलाभात् तदन्तग्रहणं व्यर्थमिति शङ्क्यम्। अत्र काण्डान्तात् अन्तग्रहणम् अन्तग्रहणविषये अत्र चर्चा क्रियमाणा वर्तते। अतः तद्विषये चर्चां वयं करिष्यामः, परन्तु लुक् यः आदौ अवगतः मूले तम् एकवारम् इतोपि पश्यामः। आदौ प्रमाणे द्वयसजदग्ने मात्रचः इत्यनेन मात्रच विहितः कस्मात् द्विकाण्डे इति शब्दात्। तस्य प्रमाणे लः इत्यनेन लुक् भवति। तत्रापि द्विगुः अस्ति चेत् नित्यतया लुक् भवति इति द्विगोर्नित्यम् इत्यनेन उच्यते। एवं खलु। तत्र द्विगोर्नित्यम् इत्यपि तत्र वार्तिकमेव अस्ति। तदिदम् उभयमपि वयं तत्र वार्तिकसङ्ख्या अपि कोष्ठयोः प्रदत्ता वर्तते मूले। प्रमाणे लः द्विगोर्नित्यम् इति आभ्यां वार्तिकाभ्यां नित्यतया अत्र प्रमाणवाचकस्य लोपः भवति इति, नाम विकल्पः क्वचित् प्राप्यमाणः स्यात्, तद् अग्रे तद्धितेषु एव स्फुटीभविष्यति, परन्तु नित्यतया लः भवति अर्थात् लुक् भवति इति भावः इत्यस्ति। अतः किम् अवशिष्यते? द्विकाण्ड इत्येव अवशिष्यते। तत्र द्विगोः इत्यनेन ङीप् प्राप्तः भवति, परन्तु काण्डान्तात् क्षेत्रे इत्यनेन सह ङीप् निषिध्यते। अतः अदन्तलक्षणटाप् एव भवति। अतः तत्र द्विकाण्डा इत्येव प्रयोगः स्त्रीलिङ्गे भवति टापन्तः। समीचीनम्। अधुना आगच्छामः। व्याख्याता कान् विचारान् प्रस्तुवन्नस्ति। कथयति न च काण्डात् इत्यस्य प्रातिपदिकविशेषणतया, नाम काण्डात् क्षेत्रे इत्येव यदि कथयति, प्रातिपदिकात् इति यदनुवर्तते तस्य विशेषणतया तदन्तलाभः भवत्येव खलु, काण्डान्तात् इति लाभः भविष्यत्येव खलु। अतः तदन्तग्रहणं व्यर्थम् इति शङ्क्यं, नाम इति न शङ्क्यम् इति। कुतः कथयति?
असति ह्यन्तग्रहणे नाम यदि अन्तग्रहणं सूत्रे न क्रियेत क्षेत्र इत्येतत् काण्डस्य एव विशेषणं स्यात्। क्षेत्रे इति यदुक्तं खलु तत् काण्डस्य एव विशेषणं स्यात् श्रुतत्वात् नाम साक्षात् सूत्रे श्रूयमाणं वर्तते अतः कृत्वा क्षेत्रे यः नाम तर्हि सूत्रार्थः कः लभ्येत इति कथयति। क्षेत्रे यः काण्डशब्दः तदन्तादिति लभ्येत नाम क्षेत्रार्थे यः काण्डशब्दः प्रयुज्यते तदन्तात् तर्हि एवं रीत्या अर्थः लभ्यते चेत् का आपत्तिः का अनिष्टता कथयति। एवञ्च द्विकाण्डा क्षेत्रभक्तिः इत्यत्र द्विकाण्डशब्दस्य एव क्षेत्रवर्तित्वात् काण्डशब्दस्य प्रमाणवाचित्वात् ङीपनिषेधो न स्यात् इति। एवं खलु द्विकाण्डशब्दस्य एव क्षेत्रवर्तित्वं स्यात् काण्डशब्दस्य प्रमाणवाचित्वात् नाम काण्डशब्दस्तु तत्र प्रमाणवाचकत्वं भजते इति कृत्वा ङीपनिषेधः एव न स्यात् इति काचिदापत्तिः अत्र प्रकट्यमाना वर्तते। नाम अन्तग्रहणाभावे क्षेत्रे यः काण्डशब्दः तदन्तात् ङीपनिषेधः स्यात् इति अर्थः खलु लप्स्यते। परन्तु इदानीं द्विकाण्डशब्दः यः वर्तते सः द्विकाण्डशब्दः नाम तत्र तस्य एकदेशः यः काण्ड इति वर्तते सः परिमाणवाचकः वर्तते खलु तदेव कथयति। एवञ्च द्विकाण्डा क्षेत्रभक्तिः इत्यत्र द्विकाण्डशब्दस्य एव क्षेत्रवर्तित्वात् नाम द्विकाण्डशब्दस्य एव क्षेत्रवर्तित्वं तत्र स्यात्। तत्र विद्यमानस्य क्षेत्रशब्दस्य तु तत्र क्षेत्रवाचकत्वं न स्यात् वा न वा। यतोहि काण्डात् क्षेत्रे इत्युक्ते सति नाम काण्डशब्दः एव क्षेत्रवाचकः अपेक्षितः भवति न तु द्विकाण्डशब्दः। एवं खलु तत्र च यः समासे काण्डशब्दः सः तु प्रमाणवाचकः क्षेत्रवाचकः न इति कृत्वा ङीपनिषेधः न स्यात् ङी प्रवर्तेत अतः अन्तग्रहणं कृतम् इति कश्चन विचारः उद्ग्रन्थस्थः अत्र व्याख्यात्रा उक्तः वर्तते। कथयति द्वाभ्यां काण्डाभ्यां काण्डप्रमितक्षेत्राभ्यां क्रीता द्विकाण्डी बडवा इत्यत्र ङीपनिषेधः स्यात् अतः अन्तग्रहणम्। अत्र ङीप अपेक्षितः एवं खलु। तर्हि काण्डात् क्षेत्रे इत्येव यदि सूत्रं वर्तते मानवः काण्डात् क्षेत्रे तर्हि द्वाभ्यां काण्डाभ्याम् अर्थात् काण्डप्रमिताभ्यां क्षेत्राभ्यां क्रीता तदा तत्र प्रमाणार्थप्राधान्ये सति द्विकाण्डी बडवा इत्यत्र ङीपः निषेधः स्यात् किञ्च टाप् प्रसक्तः स्यात् द्विकाण्डा वडवा इति अनिष्टं रूपं स्यात् तत्तु नापेक्षितं द्विकाण्डी वडवा इत्येव रूपम् अपेक्षितं तन्मा भवतु अतः अन्तग्रहणं तत्र कृतं वर्तते। अन्तग्रहणसामर्थ्यात् तु क्षेत्रे यः काण्डान्तशब्दः द्विकाण्डी बडवा इत्यत्र द्विकाण्डशब्दः यः द्वाभ्यां काण्डप्रमितक्षेत्राभ्यां क्रीता इत्यत्र तु द्विकाण्डशब्दः यः वर्तते सः शब्दः क्षेत्रार्थे वर्तते एवं खलु न तु क्रेष्यते या वडवा तस्यार्थे नास्ति इति कृत्वा तत्र ङीपः निषेधोऽपि भवति इति। यदि अन्तग्रहणं न कृतं तर्हि अनपेक्षिते स्थले अपि नाम द्विकाण्डी बडवा इत्यत्रापि ङीपः निषेधः स्यात् इति उच्यते इति कश्चन विशेषः अत्र वर्तते। अन्तग्रहणसामर्थ्यं यद्यपि मूले एते विचाराः न सन्ति अत्र उक्ताः परन्तु यदा शङ्कायाः आरम्भः जातः एव तर्हि तस्य समाधानमपि अत्र अवगन्तुं शक्यं क्लेशाय न स्यात् इति चिन्तयामि। परन्तु सूक्ष्मस्य चिन्तनस्य अपेक्षा तु अस्ति एव भवतु इति
कश्चन विशेषः उक्तः। इदानीं प्रत्युदाहरणं प्रस्तौति। क्षेत्रे किं द्विकाण्डी रज्जुः इति। क्षेत्रे इति नोच्येत, काण्डान्तात् इत्येव उच्येत खलु। तर्हि तत्र क्षेत्रार्थः यदि नास्ति, रज्ज्वादीनाम् अर्थः यदि वर्तते, तत्रापि ङीपः निषेधः स्यात्, यथा द्विकाण्डी वड्वा इत्यत्र। परन्तु तत्र तु अन्तग्रहणाभावे व्युत्पत्तिः, आपत्तिः, अनिष्टापत्तिः प्रकटिता। तत्र तु क्षेत्रे इति पदाभावे अनिष्टापत्तिः प्रकट्यमाना वर्तते। किमुक्तं? द्विकाण्डी रज्जुरिति। तत्र पूर्ववत् मात्रचो लुकि, नाम तदेव प्रमाणे द्वयस इत्यनेन मात्र च प्रत्ययः भवति। तस्य प्रमाणे लः द्विगोर्नित्यमिति वार्तिकद्वयेन नित्यतया लोपः लुक् भवति। द्विगोः इति ङीप्, नाम द्विगोः इत्यनेन ङीप् भवति। तर्हि द्वे काण्डे प्रमाणम् अस्याः रज्ज्वाः इति विग्रहः खलु कर्तव्यः। मानवः द्विकाण्डिति शब्दः भवति। अत्र द्विगोः इत्यनेन ङीप् प्रत्ययः भवति। कुतः? क्षेत्रार्थः अत्र नास्ति। तदेव कथयति अग्रे, क्षेत्रवृत्तित्वाभावात् न तन्निषेधयति भावः। नाम अत्र द्विकाण्डशब्दः क्षेत्रवृत्तिः वर्तते, नाम क्षेत्रार्थे वर्तते। अतः कृत्वा एव तत्र निषेधोऽपि न प्रवर्तते इति भावः इत्युक्तम्। समीचीनम्। ततः अग्रे उच्यते, ननु इत्यत्र ननु अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितृक् इति पूर्वसूत्रे। इदानीं केचन विचाराः ये मूले नोक्ताः तथापि विचार्यमाणाः वर्तन्ते, ते क्रियमाणाः वर्तन्ते। अस्तु, यथा सामर्थ्यं यथाशक्ति शृण्मः, श्रोतुं च अवगमनं श्रुत्वा अवगन्तुं च यत्नं कुर्मः। अस्तु, किं कथयति? ननु अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितृक् इति पूर्वसूत्रे परिमाणशब्देन किं परिच्छेदकमात्रं विवक्षितं? नाम प्रश्नः, किं परिच्छेदकमात्रं विवक्षितम् उत ऊर्ध्वमानं किलोन्मानं परिमाणं तु सर्वतः आयामस्तु प्रमाणं स्यात् इति वार्तिकानुसारेण परितः सर्वतः आरोहतः परिणाहतः च येन मीयते तत्परिमाणम् इति आढक अत्र पाठः द्रष्टव्यः, कुम्बोद्यव पाठभेदः सकृत् द्रष्टव्यः। आम्, आढककुडवाद्येव इति अस्ति। कुडवशब्दविषये पूर्वं चर्चितं खलु। पुनः पठामः। तत्र उक्तं खलु, ननु पुनः आरम्भात् पठन्नस्मि। अपरिमाण इति पूर्वसूत्रे परिमाणशब्देन किं परिच्छेदकमात्रं विवक्षितं? नाम येन यः परिच्छेदकः भवति, द्रोणः, बिस्तः, खारी इत्यादिकम्। उत ऊर्ध्वमानं किलोमानं, यतोहि परिमाणानि अपि बहुविधानि भवन्ति। ऊर्ध्वमानं किलोन्मानम्, ऊर्ध्वमानं किल उन्मानं, परिमाणं तु सर्वतः आयामस्तु प्रमाणं स्यात् इति वार्तिकारेण एवं परिमाणस्य अन्येपि कोटयः उच्यन्ते। परितः सर्वतः आरोहतः परिणाहतश्च येन मीयते तत्परिमाणं, नाम परितः वा सर्वतः वा ऊर्ध्वमानं वा अधोभागे विद्यमानं मानं वा सर्वविधमपि येन मीयते तत्परिमाणम् इति उच्यते। परिमाणं मीयते तत्परिमाणम् इति येन मीयते तत्परिमाणम् इति आढककुडवाद्येव आयाम व्यावृत्तं विवक्षितम्। तत्र विषयद्वयम् उक्तम्। एकं तु उक्तं खलु, नाम पूर्वं परिमाणशब्देन किं परिच्छेदमात्रकं विवक्षितम् इति एकम्, उत अर्थात् अथवा ऊर्ध्वमानं किलोन्मानम् इत्यतः आरभ्य
आढककुड्वाद्येव आयामव्यावृत्तं विवक्षितम्। नाम तत्र ऊर्ध्वमानं ऊर्ध्वमानम् उन्मानम् एतादृशं सर्वं यत् सर्वतः परितः ऊर्ध्वम् अधः सर्वविधमपि तत्र आयामविशेषः येन परिमीयते तद् परिमाणत्वेन विवक्षितं वा इति तत्र उच्यते नाद्यः। नाम तत्र परिच्छेदकमात्रत्वमेव विवक्षते इति नास्ति। तथा स्वीकारे सति का आपत्तिः इति कथयति अग्रे। तथा सति द्वौ हस्तौ प्रमाणम् अस्याः इति विग्रहे द्विहस्ता भित्तिः इत्यत्र पूर्ववत् मात्रचोलुकी ङीपनिषेधः न स्यात् यदि परिच्छेदकमात्रत्वमेव गृह्यते। न द्वितीयार्थः अपि न, नाम ऊर्ध्वमानम् इत्यादयः अर्थाः अपि न स्वीक्रियन्ते। कुतः? तथा सति काण्डशब्दस्य आयामप्रमाणपरतया उक्तपरिमाणपरत्वाभावेन अपरिमाण इत्यनेन एव द्विकाण्डक्षेत्रभक्तिः इत्यत्रापि ङीप निषेधसम्भवेन काण्डान्तात् क्षेत्रे इति सूत्रारम्भवैयर्थ्यात् इति उभयतः पाशारज्जुरिति चेत् उभयतः पाशारज्जुः इति चेत् द्विकाण्डी रज्जु उभयतः पाशारज्जु इति एतत् कीदृशम् उदाहरणमत्र चर्च्यमानमस्ति इति द्रष्टव्यम्। उभयतः पाशारज्जुः, पाशा इति पृथक् रज्जुः इति पृथक्। पश्यामः। उभयतः पाशारज्जु इति चेत् नाम पाशारज्जुः नाम उभयतः अपि क्लेशः अस्ति वा, नाम एषा रज्जुः पाशभूता एव वर्तते इति विवक्षितं वा, क्लेशः एव वर्तते। नाम यदि उभयतः अपि परिमाणशब्दः परिमाणस्य एवं परिच्छेदकत्वं वा ऊर्ध्वमानत्वं वा इति सर्वं यदि स्वीक्रियते तर्हि उभयतः अपि पाशारज्जुः नाम क्लिष्टारज्जुः इति विवक्षितं वा इति चिन्तयामि। यतोहि पाशा इति परिमाणान्तत्वं तु नास्ति खलु। अस्तु, अग्रे पश्यामः एकवारम्। इति चेत् सत्यं कथयति अपरिमाण इति पूर्वसूत्रे पारिभाषिकमेव परिमाणं विवक्षितं, न तु आयामोऽपि। नाम पारिभाषिकं परिमाणमेव विवक्षितः, आयामस्तु तत्र न विवक्षितः। तर्हि पारिभाषिकं परिमाणं किम् इति चेत् परिच्छेदकमात्रत्वं वा पश्यामः कथयति। तर्हि आयामः तु नास्ति, नाम ऊर्ध्वमानसदृशः यः आयामः वर्तते सः अत्र न गृहीतः। ऊर्ध्वमान आयामादिकम् अत्र न गृहीतम् इति। ततश्च द्विहस्ताभित्तिरित्यत्र अपरिमाण इति ङीपनिषेधो निर्बाधः। काण्डान्तादिति सूत्रं तु काण्डान्तात् क्षेत्रे एव ङीपनिषेधः, नान्यत्र द्विकाण्डी रज्जुः इत्यादौ इति नियमार्थमिति अन्यत्र विस्तरः। परन्तु एतेन एतदुक्तं खलु पारिभाषिकमेव परिमाणम् इति। तर्हि पारिभाषिकपरिमाणं कथं निश्चीयते? पारिभाषिकपरिमाणं नाम तत्र परिच्छेदकमात्रत्वम् इत्येव वा? अत्र तत्त्वबोधिनीकारः कथयति यदाहुः ऊर्ध्वमानं किलोन्मानं परिमाणं तु सर्वतः आयामस्तु प्रमाणं स्यात् संख्या बाह्यात् सर्वतः इति। अतएव द्विहस्ताभित्तिरित्यत्र ङीप् न भवति इति चेत् अत्राहुः नियमार्थम् इदं क्षेत्रे एव निषेधः यथा स्यात्। क्षेत्रार्थे एव निषेधः यथा स्यात् काण्डशब्दस्य, रज्ज्वर्थे न स्यात्। तदर्थम् अत्र सूत्रस्य काण्डान्तात् क्षेत्रे इत्यस्य सूत्रस्य अपेक्षा वर्तते। तदेव कथयति तथा च द्विकाण्डी रज्जुः इत्यत्र ङीवेव सूत्रारम्भस्य फलमिति। नाम अत्र ङीवेव यथा स्यात् इति सूत्रारम्भस्यास्य फलं भवति, प्रयोजनं भवति इति। परन्तु व्याख्यात्रा एतदुक्तं खलु किं नाम पारिभाषिकमेव अत्र परिमाणं विवक्षितं। तर्हि पारिभाषिकं प्रमाणं व्याकरणे क्व विवक्षितम् इति द्रष्टव्यम्। अग्रे तु तत्र प्रथमविधायके सूत्रे तु परिमाणम् इत्येव उच्यते। नाम
तत्र प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा तत्र द्रोणादयः परिच्छेदकत्वेन स्वीक्रियन्ते। तर्हि परिच्छेदकमात्रत्वमेव पारिभाषिकत्वेन व्याकरणशास्त्रे गृह्यते वा इति द्रष्टव्यं। तादृशं सूत्रं सद्यः न स्मरन्नस्मि, येन परिमाणम् इदं भवति इति उच्यते। अथवा वार्तिकं भाष्यवचनं वा तादृशं न स्मरन्नस्मि। अग्रिमेषु प्रकरणेषु क्वचित् आगमिष्यति चेत् पश्यामः। इतः पूर्वं तु परिमाणं क्वचित् परिभाषितं स्यात् इति मम तथा स्मरणे नागच्छति। प्रायः न स्यात् इत्येव चिन्तयामि। अतः तत्र परिमाणस्य पारिभाषिकत्वनिर्णये इतोपि अस्माभिः उद्ग्रन्थाः अथवा अग्रिमाणि प्रकरणानि द्रष्टव्यानि स्युः। भवतु, अयं विचारः अत्र मूलेनोक्तः, अतः व्याख्यात्रा उक्तः, यथामति अस्माभिः अवगन्तुम् अत्र यत्नश्च कृतः। अधिकविस्ताराय तु उद्ग्रन्थाः एव आश्रयणीयाः। अतः सद्यः अत्रत्यः विचारः अस्माभिः अत्र उपसंह्रियते। भवन्तः सुधीयः श्रोतारः प्रार्थ्यन्ते परिमाणशब्दः पारिभाषिकत्वेन यदि व्याकरणे केनापि सूत्रेण, मम सद्यः उपस्थितं नास्ति, श्रुतं स्यात् कदाचित्, परन्तु सद्यः वक्तुं न स्मरन्नस्मि तादृशम्। अतः तद्यदि भवन्तः स्मरन्ति क्वचित् अथवा पश्यन्ति, निश्चयेन मां तत्र वैयक्तिकरूपेण कथयन्तु इति प्रार्थये। भवतु, अग्रे सद्यः वयं गच्छन्तः स्मः। अग्रिमं सूत्रमत्र आरभामहे। सूत्रं भवति तत्र पुरुषात् प्रमाणेन्यतरस्याम् इति। अत्र पुरुषात् इति पञ्चम्यन्तं वर्तते। पञ्चमी विभक्तेः एकवचनान्तं भवति। प्रमाणे इति सप्तम्यन्तम्, अन्यतरस्याम् इति सप्तमी विभक्तिप्रतिरूपकम् अव्ययं भवति। व्याख्याता कथयति द्विगोः इति तद्धितलुकी इति ङीबिति च अनुवर्तते। नाम द्विगोः इति सूत्रमेव अस्ति। अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितलुकी इत्यस्मात् सूत्रात् तद्धितलुकी इत्यनुवर्तते। किञ्च तत्र ऋन्नेभ्यो ङीप् इत्यतः ङीप् इति च अनुवर्तते। तदाह किमाह प्रमाणे य इत्यादि मूले द्रष्टव्यं। प्रमाणे यः पुरुषः तदन्तात् द्विगोः ङीप्स् वा स्यात् तद्धितलुकि सति। पुरुष इति शब्दः यत्र प्रमाणार्थे प्रयुज्यते तादृशान्तात् शब्दात् ङीप् विकल्पेन भवति तद्धितलुकि सति इति अर्थः। एवं खलु। व्याख्याता कथयति प्रमाणम् आयामः, आयामस्तु प्रमाणं स्यात् इति वचनात्, प्रायः कोशादिवचनम् अथवा वार्तिकम् एवं वार्तिकम्। तर्हि तत्र पूर्वमुक्तं खलु व्याख्यायां किम् ऊर्ध्वमानं किलोमानं परिमाणं तु सर्वतः आयामस्तु प्रमाणं स्यात् इति वार्तिकानुसारेण। तर्हि तद्वार्तिकेन एव नैव, तत्र तु प्रमाणस्य विषये उक्तम्। आयामस्तु प्रमाणं स्यात्। परिमाणविषये किमुक्तम्? ऊर्ध्वमानं किलोन्मानं परिमाणं तु सर्वतः। ऊर्ध्वमानम् उन्मानं परिमाणम्। इदं परिमाणत्वमेव पारिभाषिकत्वेन उच्यते वा इत्यपि विचारणीयम् अस्ति। भवतु, नाम सद्यः प्रमाणचर्चा वर्तते, अतः प्रमाणविषये पश्यामः। प्रमाणम् आयामः, आयामस्तु प्रमाणं स्यात् इति वचनात्। अस्तु, नाम वार्तिकमेव इदं, वार्तिकांशः एव पूर्वं पठितः। आयामो नाम दैर्घ्यम्, एवं खलु कथयति। द्वौ पुरुषौ इति मूले उक्तं खलु। द्वौ पुरुषौ प्रमाणम् अस्याः इति द्विपुरुषी, द्विपुरुषा वा परिखा इत्युच्यते।
परिखा इत्यस्य विशेषणं वर्तते। तत्र परिखा इत्यस्य शब्दस्य अर्थः द्रष्टव्यः। एवं खलु? परिखा अर्थात् महागर्तविशेषः। महागर्तस्तु न, परन्तु कदाचित् शाकविशेषाणां स्थापनाय तादृशानि शाकानि यानि नाशं न प्राप्नुवन्ति, आलुकम् इत्यादीनां स्थापनाय गर्तविशेषः क्रियते। सः गर्तविशेषः परिखा इत्युच्यते। अन्येपि अर्थाः भवितुम् अर्हन्ति, कोशः द्रष्टव्यः भवतु। आम्, तर्हि मूले किमुक्तं? द्वौ पुरुषौ प्रमाणम् अस्याः इति द्विपुरुषा वा परिखा। अस्तु, व्याख्यानुसारं गच्छन्तः भवामः। कथयति? पञ्चहस्तायामः पुरुष इत्युच्यते। पञ्चहस्तपरिमितः आयामः दैर्घ्यं यस्य भवति सः पुरुषः इत्युच्यते। पञ्चारत्निः पुरुषः इति शुल्बसूत्रात्, शुल्बसूत्रे पुरुषशब्दः एवं तत्र प्रमाणवाचकत्वेन उच्यते। अग्रे उच्यते द्वौ पुरुषौ प्रमाणम् अस्याः इति विग्रहे तद्धितार्थोत्तरप्रथमाहारे च इति द्विगुसमासः। सम्यक्। द्विपुरुष तत्र मात्र च प्रत्ययः भवति, एवं खलु? कथयति? प्रमाणे द्वयसिद्धग्ने मात्रचः इति विहितस्य मात्रचः प्रमाणे लः द्विगोर्नित्यमिति लुक्। तदेव वार्तिकद्वयं पूर्वमुक्तं खलु। तद्धितेषु एतद्वार्तिकद्वयम् अग्रे पठिष्यते, लुक् भवति। सम्यक्। तद्धितलुक् इत्यपि अनुवर्तते, एवं खलु? तदपि स्मर्तव्यम्। कथयति? अत्र उक्तरीत्या पुरुषप्रमाणस्य आयामात्मकस्य अपरिमाण इति नित्यं ङीप् निषेधे प्राप्ते, नाम ङीप् निषेधः नित्यतया प्राप्तः विकल्पार्थमिदं वचनं। नाम विकल्पेन ङीप् निषेधः भवतु, एकत्र टाबपि भवतु, तदर्थमिदं वचनमिति भावः। कथयति? अन्ये तु तदस्य परिमाणम् इति ठकः ठयः वा नाम तदस्य परिमाणम् इत्यनेन ठक् वा ठञ् वा प्राप्तः भवति, तस्य अध्यर्थपूर्वदिगोर्लुगुसंज्ञायाम् इत्यनेन लुग् भवति। कथयति? तत्र हि उत्तरसूत्रानुरोधात् परिमाणशब्देन परिच्छेदकमात्रं गृह्यते। नाम उत्तरसूत्रं नाम किं? काण्डान्तात् क्षेत्रे इति वा? नाम परिमाणशब्देन परिच्छेदकमात्रं गृह्यते इत्याहुः इत्यास्तान्तावनु इति कथयन्ति ते, ये तदस्य परिमाणमित्यनेन ठक् वा ठञ् वा ठकं वा ठञ् वा विधाय अध्यर्थपूर्वदिगोर्लुगुसंज्ञायाम् इत्यनेन लुकं कथयन्ति। तेषां मत इदम्। अस्तु, अग्रे गच्छामः। द्विपुरुषी द्विपुरुषा वा परिखा इति कथयति? तिर्यक् द्विपुरुषायता इत्यर्थः। दुर्गं परितः तत्संरक्षणार्थः जलाशयः परिखा। ओह, परिखा शब्दस्य अयमपि अर्थः भवति। एवम् एवं तस्याः तावती अगाधता भवति, अथवा सा परिखा तथा अगाधः भवति। द्वयोः पुरुषयोः तत्र प्रमाणं भवति अगाधतायाः। तत्र जलं पूर्यते, येन कारणेन तत्र शत्रुः सरलतया यथा तत्र दुर्गे प्रवेशं कर्तुं न शक्नुयात् यथा, तदर्थम् एवम् उच्यते। सम्यक्। प्रकृतसूत्रेण विकल्पेन ङीप् निषेधः भवति, अतः एकस्मिन् पक्षे ङीप् भवति, अपरस्मिन् पक्षे ङीप् निषिद्धः भवति। ङीप् निषेधपक्षे अदन्तलक्षणष्टाप् प्रवर्तते, अतः द्विपुरुषी द्विपुरुषा इति उभयथापि प्रयोगाः भवन्ति इति भावः। समीचीनम्। आम्, इति एतावान् विशेषः अस्मिन् सूत्रे अत्र वर्तते। इदानीं वयम् अग्रे सरामः। व्याख्याता अग्रिमसूत्रे प्रवेशात् पूर्वं किञ्चित् कथयन्नस्ति, किं कथयन्नस्ति पश्यामः।
कथयति अथ कुण्डमिव ऊधः यस्याः इति बहुव्रीहौ। कुण्डोधशब्दः कुण्डमिव ऊधः, ऊधः नाम तत्र नाम स्तनभागः यः भवति खलु तस्य उपरि अथवा स्तनभागे विद्यमानस्थौल्यविशेषः इति, यत्र क्षीरसञ्चयः जायते तत् कुण्डम् इव वर्तते यस्याः सा इति विग्रहः उच्यते। अतः कुण्डमिव ऊधः नाम स्त्रीगव्यादेः दुग्धाधारं स्थानम् इति अपि केचन नाम ऊधशब्दस्य व्याख्यां कुर्वन्ति कोशादिषु। स्त्रीगव्यादेः नाम तत्र स्त्रीगवादेः नाम स्त्रीणां वा गो इत्यादयः अथवा येऽपि क्षीरधारिणः प्राणिनः भवन्ति, प्राणिन्यः वा भवन्ति, प्राणिन्यः एव भवन्ति एवं खलु। तत्र दुग्धस्य आधारभूता नाम यत्र दुग्धसञ्चयः भवति, शिशोः कृते दुग्धपानात् प्राग् वा अथवा वयं गोदोहनात् प्राक् गोस्तनभागे पश्यामः तादृश आधारविशेषं स्तनात् पृष्ठे विद्यमानः स्थलविशेषः यत्र क्षीरस्य सञ्चयः भवति ऊदः इत्युच्यते। अस्तु, तद् कुण्डमिव कुण्डाकारकमिव भवति यस्याः एवं खलु। तत्र कुण्डशब्दस्यापि बहवः अर्थाः भवितुम् अर्हन्ति, कोशः द्रष्टव्यः। तत्र जलसञ्चयः यस्मिन् पात्रविशेषे स्थानविशेषे वा क्रियते तदपि कुण्डम् इत्युच्यते। अस्तु, तर्हि तत्र कथयति अथ कुण्डमिव ऊधः यस्याः इति बहुव्रीहौ कुण्डोधसशब्दः। तर्हि कुण्डसु ऊधससु अनेकवन्यपदार्थ इति समासः प्रातिपदिकसंज्ञा सुब्लुक्। कुण्ड ऊधस् गुणः भवति कुण्डोधस्, ऊधः ऊधसि ऊदहांसि नपुंसकलिङ्गे शब्दः अयम्, अतः कुण्डोधस् इति शब्दः सकारान्तः लभ्यते। कथयति तत्र विशेषमाह नाम तत्र विशेषः उच्यते। कः विशेषः उच्यते तदर्थमग्रे सूत्रं पठ्यते। ऊधसोऽनं इत्यस्ति। ऊधसः इति षष्ठ्यन्तं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। अनङ् इति प्रथमान्तं भवति। तत्र इदं पाञ्चमिकं सूत्रं भवति, स्त्रीप्रत्ययप्रकरणस्थं नेदन् सूत्रं। पश्यन्तः स्मः वयं पञ्चमाध्याये चतुर्थे पादे 13-शततमं सूत्रमिदम्। अतः तत्र कथयति व्याख्याता बहुव्रीहौ सक्तिक्षणो स्वाङ्गादशचैत्यतः बहुव्रीहौ इत्यनुवृत्तं षष्ठ्या विप्रणम्यते। ऊधस इत्यनेन विशेष्यते तदन्तविधिः तदाह अपि च समासान्ताः इति अधिकारे अपि इदं भवति, तदपि स्मर्तव्यम्। अस्तु, तर्हि तत्र ऊधोऽन्तस्य नाम सूत्रार्थं यदि पश्यामः, ऊधोऽन्तस्य नाम ऊधस् इति अन्ते वर्तते यस्य तस्य बहुव्रीहौ सक्तिक्षणो इत्यतः अनुवृत्तं खलु। बहुव्रीहेः अनङादेशः स्यात्, अनङ् इति आदेशो भवति स्त्रियाम् इति इत्युच्यते। इतः अग्रे किमिह उच्यमानं वर्तते, किं विवरणम् अग्रे वर्तते, तत्सर्वं वयम् अग्रिमे पाठे पठिष्यामः के च अत्र विशेषाः वर्तन्ते इति। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। आम्, मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे एषः 20तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।